यानि देवतानि समागतानि पुम्मानि वायानि वहन्तलिके लभ्येव भूता सुमना भवन्तु अतोऽपि सत्त्वच्च सुनन्तु भासितं तस्मै भूतानि तामेत लभ्ये मित्रं करोत मानुषिया पदाय दिवाचरत्तो बलिं तस्मै नेरत्तद अपमत्तायं किञ्चिदित्तं हितबाहुरं वातव्येतु वायं रतनं पणितं ननु समं अपि तथागतेन इदं विबुद्धे रतनं पणितं एतेन सत्येन सुभक्तिहोतो भयं विरागं नमतं पणितं यतज्जगादज्ञमुनिसमाहितो न तेन धम्मेन समधिकिञ्चिदं विदं मे रतनं पणितं एतेन सत्येन सुभक्तिहोतो यं बुद्धश्रेष्ठो परिवन्नये शुचिं समाधिमानं तरिकन्यमाहो समाधिना तेन समो न विद्यतीदं विदं मे रतनं पणितं एतेन सत्येन सुभक्तिहोतो ये पुग्गला अष्टशतं प्रसप्ता चत्वारि एतानि युगानि हन्ति वेदज्ञिनेया सुगतस्य शावका एतेषु दिन्नानि महाफलानि इदं विसङ्गे रतनं पणितं एतेन सत्येन सुभक्तिहोतो ये सुपयुक्ता मनसा दर्शेन निक्कामिनो गौतमशासनं नीते भक्तिपत्तामतं विधाय लब्धामुदानि भूतिं भुञ्जमाना इदं विसङ्गे रतनं पणितं एतेन सत्येन सुभक्तिहोतो यदिन्द्रकीलो पटविंसितोऽधिया चतुर्विवादे विरसम्पदं दियो तदोपमं सत्पुरुषं वदामि यो अरियसत्यानि अरिच्च पश्यति इदं विसङ्गे रतनं पणितं एतेन सत्येन सुभक्तिहोतो ये अरियसत्यानि भावयन्ति गम्भीरमन्येन सुदेशितानि किञ्चापि देवं विभुरप्रमत्तारते भवन्नक्रमङ्गादियं धीतं विसङ्गे रतनं पणितं एतेन सत्येन सुभक्तिहोतो दर्शनसम्पदाय तयस्तु धम्मादयितभान्ति सक्काय दिट्ठिविचिकित्सितं च शीलब्धं वापि यदस्ति किञ्चिदतो अपाये च विप्रमुक्तो तथापितानानि अबभ्यो गातुम् इदं विसङ्गे रतनं पणितं एतेन सत्येन सुभक्तिहोतो किञ्चापि शोकं मं करोति पापकं कायेन वाचा उदचेतसा वा अबभ्यो तस्य पटिच्छादाय अबभ्यतादिष्टपदस्य उत्थायितं विसङ्गे रतनं पणितं एतेन सत्येन सुभक्तिहोतो अनपगुम्भे यथा बुद्धिखड्गे किम्मानमासे पटमस्मिन् किम्मे ततोपमं धम्मवरं देशैनिवानगामिं परमं हिताय इदं विबुद्धे रतनं पणितं एतेन सत्येन सुभक्तिहोतो वरोहरन्यो वरदो वराहरो मनुत्तरो धम्मवरं देशैनं विबुद्धे
රතනං පනිතං ඒතේන සච්චේන සුවත්ති හෝතු කීනං පුරාණං නවන්නත්ති සම්භවං විරත්ත චිත්තායතිකේ භවන්නින් දේකීන බීජා විරුල්ලිච්ඡං දානිබ්බන්ති දීරායතායං පදීපෝ ඉදම්පි සංඝේ රතනං පනිතං ඒතේන සච්චේන සුවත්ති හෝතු යායිද භෝරානි සමාගතානි ගුම්මානි වායානි වහන්තනික්කේ තථාගතං දේව මනුස්ස පූජිතං බුද්ධං නමස්සාම සුවත්ති හෝතු යානිද භූතානි සමාගතානි ගුම්මානි වායානි වහන්තනික්කේ තථාගතං දේව මනුස්ස පූජිතං ධම්මං නමස්සාම සුවත්ති හෝතු යානිද භූතානි සමාගතානි ගුම්මානි